इदानीं संस्कृतसमलङ्कृतां वार्तावलीं विभूषयितुं संस्कृतस्यैव महिमानं ख्यापयति संस्कृतज्ञः वाराणसीयः विद्वद्वरेण्यः सर्वतन्त्रस्वतन्त्रः आचार्यः कमलेशदत्तत्रिपाठिवर्यः। नमस्कारः कमलेशदत्तत्रिपाठी महोदय। वार्तावली पक्षतः सर्वप्रथमं भवते हार्दं स्वागतं व्याहरामि। अत्र नवदिल्ल्यां वैश्विक प्राच्यविद्यासम्मेलनार्थं भवान् उपस्थितः भवान् अत्र। तर्हि भवान् तु मूलतः बनारस हिन्दूविश्वविद्यालये कार्यरतोऽस्ति, प्रतिष्ठितपदं तत्र अलङ्करोति भवान्। ज्ञातुम् इच्छामि संस्कृतस्य अध्ययनं प्रति कथं भवतः रुचिः कदा च सञ्जाता इति? मम अभिजनः प्रयागः वर्तते। शिशुकालतः एव मया संस्कृतं न केवलं श्रुतं, संस्कृतं प्रति स्वाभाविकोऽनुरागः तत्र जागर्ति स्म। अतः अत्यन्तं प्रारम्भे एव शैशवे एव अस्माभिः संस्कृतम् अधीतं पाठरूपेण। अस्माकं संस्कृताध्ययनं प्रति, संस्कृतभाषां प्रति पुस्तकीनः तावत् नैव कश्चन अनुरागः। अस्माकं तु स्वभावतः एव कुले एव संस्कृतस्य संस्कारः आसीत्। संस्कृतभाषायास्तु नानारूपाणि परिज्ञायन्ते। संस्कृतं कथं परिज्ञेयं, भाषारूपेण अथवा ज्ञाननिधिरूपेण? संस्कृतं नाम न केवलं भाषा, संस्कृतं तु संस्कृतिरेव वर्तते। अत एव संस्कृतम् अस्माकं दर्शनं, संस्कृतम् अस्माकीना जीवनपद्धतिः, संस्कृतम् अस्माकं ज्ञानराशिः सर्वमेव संस्कृतमयं वर्तते। संस्कृतं विहाय का कल्पना अस्माकं जीवने भवितुम् अर्हति? अतः भाषारूपेण, ज्ञानसम्पत्रूपेण, ज्ञाननिधिरूपेण, ज्ञानप्रवाहरूपेण, कलारूपेण, विचाररूपेण सर्वथा संस्कृतमेव अस्माकं जीवने आसीत्, वर्तते, आशास्महे भविष्यति च। तर्हि सर्वैरेव अनुकरणीयमिदं यथाशक्यम्। एवं अस्माभिः एतदपि दृष्टं यत् या इदानीं प्राच्यविद्येति कथ्यते, यस्याः प्राच्यविद्यायाः इदं सम्मेलनम् इदानीं प्रवर्तते, तस्मिन् सम्मेलने प्राच्यविद्यायाः आधुनिकम् अध्ययनं यथा भवति तत्सर्वम् अस्माभिः पारम्परिकैः विद्वद्भिः तावत् सम्यक् रूपेण ज्ञातव्यं। तथैव यत् पारम्परिकं विधानं वर्तते, या पारम्परिकी अध्ययनपद्धतिः वर्तते, तयापि अस्माकं तया सह अस्माकं सम्यक् सम्बन्धः तावत् अवधारणीयः। प्राच्यविद्यायाः अन्तर्गतं गणित, कला, विज्ञानादिविषयाः अपि समाविष्टाः। मूलम् एव वर्तते। सर्वम् अपि शास्त्ररूपेण तत्र वर्तते। इतिहासोऽपि एवं किं नास्ति तत्र? किं यदपि साहित्यं, भाषाशास्त्रं, भाषाविधानं, तत्र आधुनिकं यद् विज्ञानरूपेण, साइंस् रूपेण कथ्यते, तदपि तत्र मूलतया वर्तते एव। अन्यानि शास्त्राणि वर्तन्ते, आन्वीक्षिकी, त्रयी, वार्ता, दण्डनीतिश्च शाश्वती इति विद्याः। तर्हि प्राच्यविद्यायाः प्रचारप्रसारार्थम् आधुनिके काले किम् अस्ति करणीयं? युवजनो, बालजनो वा कथं तत्र आकृष्टः स्यात्? प्राच्यविद्यायाः अध्ययनं यदा प्रारब्धं
तदा उद्देश्यं द्विविधमासीत्। प्राच्यविद्यानां ज्ञानं कथं वर्धेत पाश्चात्येषु देशेषु एकविधम्, अपरञ्च इदमपि आसीत् यत् एतत् सर्वं ज्ञात्वा ये वैदेशिकाः विशेषतस्तु पाश्चात्याः तैः इत्थमपि मनसि विचारितं यत् एतानि सर्वाणि शास्त्राणि एवं अध्येतव्यानि येन येषां खण्डनमपि कर्तुं पारयामो वयम्। अत एव प्राच्यविद्यायाः अध्ययने द्विविधा तावत् सरणी दृश्यते। एका सरणिः शुद्धज्ञानरूपस्य, अपरा च सरणिः वर्तते एतेषां ज्ञानानां तथा अस्माकं ज्ञाने लयः स्यात् यथा अस्माकं ज्ञानपरम्परा वर्धताम्। तर्हि एतदर्थं तु संस्कृतस्य प्रचारप्रसारः अपरिहार्यः। एवं संस्कृतस्य प्रचारः प्रसारः एव न, संस्कृतम् अस्माकं जीवने वस्तुतः प्रतिष्ठां लभेत इति करणीयं। वास्तविकं शास्त्रादिकं तत्र प्रतिष्ठां लभेत। ये च यानि च शास्त्राणि ऋषिभिः प्रदत्तानि वर्तते तेषां शास्त्राणां रक्षणं भवेत्, भाषायाः प्रसारः भवेत्। भाषया विना शास्त्राणाम् अनुशीलनम् एव न कर्तुं शक्यते। अत एव प्रथमं लोकप्रियरूपेण भाषायाः प्रसारो भवेत्। तत्र तत्र प्राथमिकशिक्षासु, माध्यमिकशिक्षासु, उच्चशिक्षासु तत्र संस्कृतस्य समीचीनं स्थानं दीयेत। अत एव सर्वम् अस्माभिः ज्ञातव्यम्। तर्हि आधुनिककालः तु विज्ञानप्रविधिमयः कालः, अन्तर्जालमयः कालः। तर्हि अन्तर्जालादिविषये संस्कृतेन कथं शिक्षणीयम्? प्रविधिः परिवर्तमानः भवति, अत एव प्रविधेः परिवर्तनं तु भविष्यत्येव। प्रविधेः कथम् उपयोगः स्यात् इति अस्माभिः विचारणीयम्। तत्र प्रविधिः प्रधानो नास्ति, विधिः प्रधानो नास्ति, वस्तुतः उद्देश्यं तत्र प्रधानं भवति। कस्मै प्रयोजनाय प्रविधेः उपयोगः क्रियते? यदि ज्ञानरक्षणार्थं, ज्ञानप्रसारार्थं प्रविधेः प्रयोगः भवति तर्हि सर्वं समीचीनम् एव भवति। परम् इदानीं पाश्चात्यचिन्तने प्रविधिः एव केन्द्रीभूता सञ्जाता। अस्माकं जीवने प्रविधिः केन्द्रभूता न वर्तते। अस्माकं जीवने प्रविधेः सम्यक् उपयोगः वस्तुतः महत्वशीलं वर्तते, महत्वपूर्णं वर्तते इति कृत्वा संस्कृतस्य अनुसरणं विधिः करोतु। संस्कृतं प्रविधेः अनुसरणं न करिष्यति। यथा वयं दूरदर्शने संस्कृतवार्ताः प्रसारयामः, तत्र च आधुनिकशब्दानां प्रयोगः अपेक्षते। यथा रेल, बैंक इमे शब्दाः, येषां कृते संस्कृतशब्दाः पूर्वकाले नासन्। तर्हि संस्कृतस्य आधुनिकस्वरूपं कथम् आपादनीयम्? कथम् उद्यात्? अयम् अत्यन्तं यथा भवती कथयति समकालीनं साम्प्रतिकं प्रश्नः एवं भवति। संस्कृतस्य सम्बन्धः स्वसमकालीनभाषया अथवा भाषाभिः सह एकमार्गीयः नासीत्, वन् वे ट्राफिक् नासीत्। इदन्तु वस्तुतः उभयमार्गीयः सम्बन्धः आसीत्। संस्कृतेन ताः भाषाः संवर्धिताः, ताः
जनिताभिः भाषाभिः सह तस्याः सम्बन्धः संस्कृतभाषायाः इत्थमासीत्। तया देशभाषातः लोकभाषातः शब्दाः गृहीताः। एतदेव इदानीम् अपि विधेयम्। इत्थमेव संस्कृतभाषा सदापि जागर्ति, सर्वदैव जागर्ति। इदानीमपि ये शब्दाः लोकभाषासु प्रसृताः वर्तन्ते, इदानीन्तनभाषासु प्रसृताः भारतीयभाषासु, अहं कथयामि भारतीयभाषासु प्रसृताः ते शब्दाः अस्माभिः आहरणीयाः एव, ते च आहर्यन्ते। इदेन इदानीमपि संस्कृतकाव्यविरचनं सञ्जीवितमस्ति। भवतु। हार्दिकः धन्यवादाः। अतीव रोचकं प्रबोधनकरं चासीत् संस्कृतविषये एतत् सम्भाषणं भवता सह। अहं स्वयमेव कृतज्ञताम् अनुभवामि, यतोहि भवत्या अहम् आकारितः, अस्माभिः वार्ता सञ्जाता, आवयोः काचन वार्ता सञ्जाता। एतेन यदि अस्माकम् एव ज्ञानं वर्धते तर्हि शोभते। नैव गुरुजनानां मार्गदर्शनं तु अपेक्षते एव अस्माभिः। बहवो धन्यवादाः, कृतज्ञ अस्मि।